नित्यानंदाय। ओम नमो भगवते नित्यानंदाय। ओम नमो भगवते नित्यानंदाय। अत श्री सद्गुरु जनानंद शतकम्। जनानंदं गुरुं वन्दे गुरुदत्तस्वरूपिणम् उज्ज्वलावत्तिभासयितं महादेवं गुरुं विभुम् अविनाशीरवधूतं भक्तानां परमागतेयं जनानन्दं गुरुर्वर्यम् अवतीर्णोऽसि भूतले स्थापितं श्रीगुरुशृङ्गे सुजातां गुरुमन्दिरम् निवसति गुरुदेवं बालरूपे सदैवतो गोपालवत् पालयति नतगणान् सदा सदा त्रिमूर्तिरवतीर्णोऽसि सद्गुरुं ब्रह्मवित्तमम् चेतनां सर्वभूतानाम् अज्ञानतिमिरापहम् नमामि जगद्वन्द्यं जनानन्दम् उपास्महे गुरुपादातनेनैव बाबू शिष्यं प्रतिग्रह नियतात्मा महावीर्यो द्युतिमान् वशी। इति श्री सद्गुरु जनानंद शतकं संपूर्णम्। ओम नमो भगवते नित्यानंदाय। ओम नमो भगवते नित्यानंदाय। ओम नमो भगवते नित्यानंदाय।